नमो नमः अभिवादय अहमस्मि अंकितः अत्र भक्तां भक्तिनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेऽस्मिन् अथ वार्ता प्रधानमंत्री गतरात्रौ आवासे विमुद्रीकरणम् अस्य प्रभावः इति विषये समीक्षोपवेशने अनुष्ठितवान् उपवेशनेऽस्मिन् वित्तमन्त्रिणां गृहमन्त्रिणां सूचना प्रसारणमन्त्रिणां च समर्थवरिष्ठाः मन्त्रिणः सम्मिलिताः अभवन् वित्तमन्त्रालयेन बैंकेषु मुद्रापत्राणाम् उपलब्धता समीक्षिता विषयेऽस्मिन् जनानां समस्याम् अभिलक्ष्य मुद्रापत्रविनिमयस्य रोगधनराशिम् आहरणस्य च सीमां विवर्धिता सम्प्रति प्रतिसप्ताहं विंशतिसहस्ररूप्यकाणाम् स्थाने चतुर्विंशतिसहस्ररूप्यकाणानि बैङ्कलेखाभ्यः आहर्तुं शक्यते मुद्रापत्रविनिमयस्य सीमा प्रतिसप्ताहं चतुस्सहस्ररूप्यकमिता विवर्त्य सार्धचतुस्सहस्ररूप्यकमिता अस्ति ए टि एम् यन्त्रादपि धनस्य सीमा प्रतिदिनं द्विसहस्रमिता रूप्यकमिता समर्थ्य सार्धद्विसहस्रमितमिता प्रधानमन्त्री अभवत् यत् पञ्चशतस्य एकसहस्रस्य च मुद्रापत्राणां विलासनेन भ्रष्टाचारः आवेदनञ्च अवरोधिष्यते निर्धनानां लाभ प्राप्णात् पदक्षेपोऽयं विहितो अस्ति पदक्षेपोऽयं सफलीकर्तुं प्रधानमन्त्रिणा बैङ्क् कार्मिकः प्रशंसिता वार्ता सम्पन्नता सम्पद्यते अधुना अभिन्नवार्ताविश्चे सह पुनरागमिष्यामः भूय तावत् शुभं मङ्गलञ्च धन्यवादः।